श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 83। रामेऽथ गोकुलगते प्रमदा प्रसक्ते हूतानुपेतयमुनादमने मदान्धे स्वैरं समारमतिसेवकवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रकवासुदेवः। नारायणोऽहमवतीर्ण इहास्मि भूमौ दत्से किल त्वमपि मामकलक्षणानि उत्सृज्य तानि शरणं व्रजमामिति त्वां दूतो जगात सकलैर्हसितः सभायाम्। दूतेऽथ यातवति यादव सैनिकैस्त्वं यातो ददर्शिथ वपुः किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्कमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलम्। कालायसं निजसुदर्शनमस्य तोऽस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षं च कथितममर्दित चास्य सैन्यं तन्मित्रकाशिपशिरोऽपि च कर्थकाश्याम्। जाट्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सः सायुज्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात्। काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः शर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि वानरनातिभीतैः भूतैः कथञ्चन वृथैः सममभ्यमुञ्चत्। तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्तमाशु विससर्जितकालचक्रम्। अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हाहेति विधृतवती खलु घोरकृत्या रोषात् सुदक्षिणमदक्षिणचेष्टितं तं पुप्लेशचक्रमपि काशीपुरीमधाक्षीत्। स खलु विविधो रक्षो घाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा खलतां गतः नरकसचिवो देशक्लेशं सृजन्नगरान्तिके झटिति हलिना युध्यन्नन्धापपाततलाहतः। साम्बं कौरव्यपुत्री हरणनियमितं सान्त्वनाथीकुरूणां यातस्तद्वाक्यरोषो धृतकरिनगरो मोचयामास रामः। ते घात्याः पाण्डवेयैरिति यदुपृतनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे। श्रीकृष्णाय परब्रह्मणे नमः।